ॐ सर्वे वै देवा देवीमुपतस्थुः काशी त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहम विद्याहम अजाहम नजाहम अधश्चोर्ध्वं च तिर्यक् चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणावुभौ बिभर्मि अहमिन्द्राग्नि अहमस्मिनावुभौ अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुनवते अहं राष्ट्री संगमनि वसूनां चिकितुषी प्रथमा यज्ञियानाम् अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु तुष्टाम् दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नासयित्रे ते नमः देवीं वाचमजयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे स्मूर्जं दुहाना धेनुर्वागस्मानुपसुष्टते तु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्ष दुहितरं नमामः पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्यजनिष्ठदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहा हतसा मातरिस्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुश्चेषा विश्वमातादिविद्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद सशोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः शेषाष्टौ वसवः शेषेकादश रुद्राः शेषा द्वादशादित्याः शेषा विश्वे देवाः सोमपा असोमपाश्च शेषा यातु धाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः शेषा सत्त्वरजस्तमांसि शेषा ब्रह्म विष्णुरुद्ररूपिणी शेषा प्रजापतीन्द्रमन्वः शेषा ग्रहनक्षत्रज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियतिकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वां श्रोत्रबिन्दुसंयुक्तस्ता तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेन वाणकोर्णः स्यान् महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता
यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या, यस्या जननं नोपलभ्यते तस्मादुच्यते अजा, एकैव सर्वत्र वर्तते तस्मादुच्यते एका, एकैव विश्वरूपिणी तस्मादुच्यते नैका। अत एवोच्यते अज्ञेयानन्ता लक्ष्या जैकानेकेति। मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी, ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी, यस्याः परतरं नास्ति शेषा दुर्गा प्रकीर्तिता। तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम्। इदमथर्वशीर्षं योधीते स पञ्चाथर्वशीर्षजपफलमाप्नोति। इदमथर्वशीर्षमज्ञात्वा योर्चां स्थापयति, शतलक्षं प्रजप्त्वापि सोर्चां सिद्धिं न विन्दति। शतमष्टोत्तरं चास्य पुरुश्चर्याविधिः स्मृतः, दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते। महादुर्गाणि तरति महादेव्याः प्रसादतः, सायमधियानो दिवसकृतं पापं नाशयति, प्रातरधियानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो पापो भवति, निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति। नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति, प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति। भौमास्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति, स महामृत्युं तरति य एवं वेद। इत्युपनिषत्। देव्यथर्वशीर्षं सम्पूर्णम्।